अनादिनिधनो देव गदाधर अक्षय पुण्डरीकाक्ष पितृमोक्षप्रदोभव अतसि पीतवास पीतवाससमच्युतं ये नमस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्र गदाधर अक्षय पुण्डरीकाक्ष पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नाम् प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ भव अनादिनिधनो देव शङ्खचक्र गदाधर पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवा समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीदपुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदोभव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पुण्डरीकाक्ष भव अतसि पीतवास पीतवाससमच्युतम् येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पुण्डरीकाक्ष भव अतसि पुष्पशङ्कासं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयम् कृष्ण कृष्ण कृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पुण्डरीकाक्ष पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणे पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्र गदाधर पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवा समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां पुरुषोत्तमम् नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदोभव अनादिनिधनो देव गदाधर अक्षय पुण्डरीकाक्ष भव अतसि पुष्पशङ्काशम् पीतव ससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीदपुरुषोत्तमं नारायणसुरश्रेष्ठलक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षयपुण्डरीकाक्ष पितृमोक्षप्रदो भव अतसि पुष्पशङ्काशं पीतवाससमच्युतं ये न मस्यन्ति गोविन्दं न तेषां विद्यते भयम् कृष्ण कृष्ण त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पुण्डरीकाक्ष पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्र गदाधर पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवा समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमम् नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ भव अनादिनिधनो देव शङ्खचक्र गदाधर अक्षय पुण्डरीकाक्ष भव अतसि पुष्पशङ्काशम् पीतवा समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीदपुरुषोत्तमं नारायणसुरश्रेष्ठलक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पितृमोक्षप्रदो भव अतसि पुष्पशङ्कासं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयम् कृष्ण कृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद पुरुषोत्तमं नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्रगदाधर अक्षय पुण्डरीकाक्ष पितृमोक्षप्रदो भव अतसि पुष्पशङ्काशं पीतवाससमच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीद नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदो भव अनादिनिधनो देव शङ्खचक्र गदाधर पितृमोक्षप्रदो भव अतसि पुष्पसङ्काशं पीतवा समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीदपुरुषोत्तमम् नारायणसुरश्रेष्ठ लक्ष्मीकान्तावरप्रद अनेन तर्पणेनाथ पितृमोक्षप्रदोभव अनादिनिधनो देव गदाधर अक्षय पुण्डरीकाक्ष भव अतसि पुष्पशङ्काशम् पीतवास समच्युतं येन मस्यन्ति गोविन्दं न तेषां विद्यते भयं कृष्णकृष्णकृपालो त्वम् अगतिर्नां गतिर्भव संसारार्णमवग्नानां प्रसीदपुरुषोत्तमं नारायणसुरश्रेष्ठलक्ष्मीकान्तावरप्रद अनेन तर्पणे नाथ पितृमोक्षप्रदो भव